वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते स्वागतं व्याहरामः। नवाह्निकमहाभाष्यस्य प्रथमाह्निके पाठः प्रचलति। अद्यतने पाठे मुख्यांशाः एते भवन्ति। शब्दार्थसम्बन्धानां नित्यत्वे किं मानम् इति पृष्टे सति लोकः प्रमाणम् इति अतीते पाठे प्रोक्तम्। यदि लोकः प्रमाणं चेत् शास्त्रस्य प्रयोजनं किम् इति अंशः विचार्यते। एवं तेषां शब्दार्थसम्बन्धानां नित्यत्वे कश्चन आक्षेपः कृतः। तस्य आक्षेपस्य निराकरणं भविष्यति। ततः शास्त्रेण धर्मनियमः इत्यत्र केचन दृष्टान्ताः अस्मिन् पाठे प्रदर्श्यन्ते। तदनन्तरम् अस्त्यप्रयुक्तः नाम अप्रयुक्ताः अपि शब्दाः केचन लोके सन्ति इत्याक्षेपः। तस्य आक्षेपस्य समाधानतया पर्यायशब्दप्रयोगः तत्र हेतुः इति निरूपणम्। तदनन्तरं ये शब्दाः न प्रयुक्ताः इति भवता उच्यते तेषां शब्दानां प्रयोगः अस्त्येव इति सप्रमाणं तेषां प्रयोगाणां प्रदर्शनम् इत्येते अंशाः अत्र विचार्यन्ते। अस्य पाठस्य आरम्भात् प्राक् उपोद्घातरूपेण केचन अंशाः। सिद्धे शब्दार्थसम्बन्धे इति वचनेन शब्दानाम् अर्थानां सम्बन्धानां च नित्यत्वं प्रतिपादितं पूर्वं तत्र प्रमाणत्वेन लौकिकाः दृष्टान्ताः उक्ताः। लौकिकदृष्टान्तस्य आश्रयणे शास्त्रस्य प्रयोजनं किम् इत्याक्षेपः तन्निवृत्तिः। तदानीम् उक्तं लोकादेव सिद्धे शास्त्रस्य प्रयोजनं किम् इत्युक्ते इदं शास्त्रं धर्मनियमाय भवति। शास्त्रेण धर्मनियमः इति प्रतिपादनम्। अस्मिन् अवसरे साधुशब्दैरेव धर्मोत्पत्तिः भवति न तु असाधुशब्दैरि इति प्रतिपादनम्। ततः ऊष तेर चक्र पेच इत्यादीनां शब्दानां शास्त्रदृष्ट्या सत्त्वेपि लोके न प्रयोगः इत्याक्षेपः। तन्निराकरणपूर्वकं वेदे तेषां शब्दानां प्रयोगसद्भावः इत्येते अंशाः अत्र प्रस्तूयन्ते। अत्र शब्दार्थसम्बन्धानां नित्यत्वे लोकः प्रमाणम् इति पूर्वमुक्तं किल। यदि तर्हि लोकः एषु प्रमाणं किं शास्त्रेण क्रियते प्रश्नः। नाम कथं पुनर्ज्ञायते सिद्धः शब्दः अर्थः सम्बन्धश्च इति शङ्कायां नाम पूर्वं यः विचारः जातः तस्य विचारस्य पुनरिदानीं स्मरणं कर्तव्यम्। पूर्वं कः विचारः जातः? कथं पुनर्ज्ञायते सिद्धः शब्दः अर्थः सम्बन्धश्च इति शङ्कायां लोकतः इत्युत्तरं दत्तं। तत्र लौकिकदृष्टान्तः उक्तः यथा घटेन कार्यं करिष्यन् कुम्भकारकुलं गत्वा आह कुरु घटं कार्यमनेन करिष्यामि इति न तद्वत् शब्दान् प्रयुयुक्षमाणः शब्दप्रयोक्ता वैयाकरणकुलं गत्वा आह कुरु शब्दान् प्रयोक्षे नाम न आह इत्यर्थः।
तावत्येव इत्युक्ते तत्र अगत्वा एव अर्थम् उपादाय नाम एकैकस्यापि शब्दस्य अर्थमुपादाय शब्दान् प्रयुङ्क्ते इत्यनेन लौकिकदृष्टान्तेन शब्दार्थसम्बन्धानां नित्यत्वम् उक्तम्। तत्र समाधानमुक्तं लोकतो अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः इति। लोकतो अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः क्रियते। किमिदं धर्मनियमः इति? नाम धर्मनियमः इत्यत्र कः अर्थः इति चेत् धर्माय नियमः धर्मनियमः, धर्मार्थो वा नियमः धर्मनियमः, धर्मप्रयोजनो वा नियमः धर्मनियमः इत्येवं धर्मनियमः इत्यत्र त्रेधा विग्रहः प्रोक्तः। भगवता भाष्यकृता अत्र वाक्यत्रयं व्यवस्थापितम्। किं तद्वाक्यत्रयम् इत्युक्ते सिद्धे शब्दार्थसम्बन्धे शास्त्रं प्रवृत्तं, शब्दे अर्थे सम्बन्धे च सिद्धे सति शास्त्रं प्रवृत्तम् इति एकं वाक्यं। कथं ज्ञायते नाम तेषां नित्यत्वं कथम् इति प्रश्ने लोकतः इति समाधानमुक्तम्। अयं द्वितीयः अंशः। तत्र लोकतः इत्यस्य आवृत्तिं स्वीकृत्य लोकतो अर्थप्रयुक्ते शास्त्रेण धर्मनियमः इति तृतीयं वाक्यम्। अनया रीत्या अत्र त्रीणि वाक्यानि नाम त्रयः अंशाः सन्ति। अत्र लोकतो अर्थप्रयुक्ते इत्यत्र लोकशब्दात् पञ्चम्यास्तसिल् इति सूत्रेण तसिल् प्रत्यये कृते लोकतः इति रूपं लोकात् इत्यर्थः। अर्थप्रयुक्ते इत्युक्ते अर्थप्रयोजनेन कुरुते। शब्दप्रयोगः अर्थबोधजनकः। शब्दप्रयोगे इत्यनेन शब्दस्य प्रयोगात् धर्मः इति लभ्यते। एवं शब्दप्रयोगे प्राप्ते व्याकरणशास्त्रेण प्रकृतिप्रत्ययविभागज्ञानद्वारा नाम का प्रकृतिः कः प्रत्ययः इत्येवं प्रकृतिप्रत्ययानां विभागज्ञानद्वारा गवादयः शब्दाः धर्मजनकाः। नाम गौः इत्यत्र काचन प्रकृतिः कश्चन प्रत्ययः इति वर्तते। अनया रीत्या प्रकृतिप्रत्ययविभागज्ञानेन गवादयः साधुशब्दाः अस्माभिः प्रयुज्यन्ते। ते एव साधुशब्दाः धर्मजनकाः भवन्ति, न तु अपभ्रंशाः ये सन्ति अर्थात् असाधुशब्दाः ये सन्ति गावी गोणी गोता गोपोतलिका इत्येवमादयः ते तु धर्मजनकाः न भवन्ति इति नियमः क्रियते। इत्याशयेन शास्त्रेण धर्मनियमः इत्युक्तम्। नाम लोके अर्थबोधनार्थं शब्दाः प्रयुज्यन्ते। अर्थबोधस्तु साधुशब्दैरपि भवति असाधुशब्दैरपि भवति, किन्तु साधुशब्दप्रयोगद्वारा एव धर्मः उत्पद्यते, न तु असाधुशब्दप्रयोगद्वारा इति शास्त्रेण धर्मनियमः क्रियते। यदि इदं व्याकरणशास्त्रं नास्ति तर्हि असाधूनां शब्दानां प्रयोगादपि अर्थबोधो जायते इति हेतोः शास्त्रं व्यर्थमेव स्यात्। अतः इदं शास्त्रं धर्मनियामकं भवति। अत्र धर्मनियमः इत्यत्र त्रेधा विग्रहः प्रोक्तः। तद्रीत्या विग्रहप्रदर्शनस्य हेतुः कः इति चेत् आदौ
धर्माय नियमः इति विग्रहः अस्ति। अत्र विग्रहे धर्मशब्दस्य असाधुशब्दनिवृत्तिरूपः धर्मः अर्थः। अत्र धर्मो नाम किम् इत्युक्ते असाधुशब्दनिवृत्तिः इत्यर्थः। धर्माय नियमः इति विग्रहे। द्वितीयः विग्रहः धर्मार्थः नियमः इति। अत्र धर्मशब्दस्य धर्मफलकः इत्युक्ते धर्मजनकः नियमः इत्यर्थः। तृतीयः विग्रहः धर्मप्रयोजनः नियमः इति। अत्र धर्मप्रयोज्यः नियमः इत्यर्थः। एवञ्च लोकव्यवहारादेव तेषां नित्यत्वे सिद्धे शास्त्रं धर्मनियमाय भवति। इदं व्याकरणशास्त्रं धर्मस्य नियामकं भवति इति उत्तरं दत्तम्। ततः शास्त्रेण धर्मनियमः क्रियते इत्युक्तम्। अत्र दृष्टान्ताः केचन उक्ताः यथा लौकिकवैदिकेषु इति कात्यायनेन उक्तम्। धर्मनियमः कथं भवति इत्युक्ते लोके यथा धर्मनियमः वेदे यथा धर्मनियमः तद्वत् अत्र शास्त्रेऽपि धर्मनियमः भवति। अत्र प्रियतद्धिता दाक्षिणात्याः यथा लोके वेदे च इति प्रयोक्तव्ये यथा लौकिकवैदिकेषु इति प्रयुञ्जते। लोके वेदे इति प्रयोक्तव्ये लौकिकवैदिकेषु इति प्रयुञ्जते। नाम लोके भवः लौकिकः वेदे भवः वैदिकः अथवा लोके प्रसिद्धः लौकिकः वेदे प्रसिद्धः वैदिकः इति अत्र तद्धितप्रत्ययान्तप्रयोगः कृतः। कुतः? प्रियतद्धिताः दाक्षिणात्याः इति। कात्यायनः वार्तिकारः दाक्षिणात्यः इति। अनन्तरं भाष्यकाराः तद्धितार्थम् अत्र समर्थयन्ति। कथम् इत्युक्ते अथवा युक्त एव तद्धितार्थः। यथा लौकिकवैदिकेषु इत्युक्ते लौकिकवैदिकेषु कृतान्तेषु इत्यर्थः। कृतान्तो नाम सिद्धान्तः। लोके तावत् अभक्ष्यो ग्राम्यकुक्कुटः अभक्ष्यो ग्राम्यसूकरः इत्युच्यते। किं नाम भक्ष्यम् इत्युक्ते भक्ष्यञ्च नाम क्षुत्प्रतिघातार्थमुपादीयते शक्यञ्च अनेन श्वमांसादिपरपे क्षुत्प्रतिहन्तुं तत्र नियमः क्रियते इदं भक्ष्यम् इदमभक्ष्यम् इति। नाम कस्यचन पुरुषस्य क्षुधा जाता क्षुधायाः निवृत्तये यत्किञ्चित् भक्षयितुं सः शक्नोति किन्तु तत्र नियमः अस्ति शास्त्रे। अभक्ष्यो ग्राम्यकुक्कुटः क्षुधा अस्ति इति तावन्मात्रेण भक्षणं क्रियताम् किन्तु ग्राम्यकुक्कुटः न भक्षणीयः। एवं ग्राम्यसूकरः न भक्षणीयः इति। इदं भक्ष्यम् इदमभक्ष्यं नाम इदमेव भक्षणीयं तद्भिन्नं न भक्षणीयम् इति नियमः अस्ति लोके। एवमेव खेदात् स्त्रीषु प्रवृत्तिर्भवति। समानश्च खेदविगमः गम्यायाञ्च अगम्यायाञ्च तत्र नियमः क्रियते इयं गम्या इयम् अगम्या इति। नाम सर्वासु अपि स्त्रीषु प्रवृत्तिः कदाचित् जायेत किन्तु इयमेव स्त्री गम्या इयं तु न गम्या इति नियमः वर्तते। तद्वत् प्रकृतेऽपि लोके नाम भाष्यकाराणाम् आशयः लोके वेदे च इति वार्तिककारेण प्रयोक्तव्ये लौकिकवैदिकशब्दप्रयोगः वार्तिककारस्य तद्धितान्तप्रयोगे प्रीतिं सूचयति
इति भाष्यकारः अभिप्रैति। अत्र लोकशब्दात् वेदशब्दात् च भवार्थे ठै प्रत्ययः विधीयते। एवञ्च लौकिकवैदिकशब्दौ न अपशब्दौ किन्तु आधाराधेयभावकल्पनया अयं प्रयोगः। यथा दृष्टान्तः कश्चन पुरुषः वनस्पतयः इति पदं प्रयुङ्क्ते, नाम वृक्षविशेषः, वृक्षः इत्यर्थः। अन्यः वनस्पतिशब्दात् दित्यादित्यादित्यपत्युत्तरपदाण्यः इति सूत्रेण ण्यप्रत्ययं कृत्वा आदिवृद्धिं कृत्वा वानस्पत्यम् इति शब्दं प्रयुङ्क्ते। वनस्पतयः इत्युक्ते वा वानस्पत्यम् इत्युक्ते वा नास्ति भेदः, किन्तु कश्चन तद्धितान्तः इतरस्तु न तथा इति। अथवा वैदिकः इत्युक्ते श्रुत्या उपनिबद्धः, एवं लौकिकः इत्युक्ते स्मृत्या उपनिबद्धः। कृतान्तः नाम सिद्धान्तः। कृतान्तोऽयमसिद्धान्तदैवाकुशलकर्मसु इति कोशः। तथा च कृतान्तेषु नाम सिद्धान्तप्रतिपादकवाक्येषु इत्यर्थः। अत्र पूर्वं किञ्चिदेव प्रोक्तं क्षुत्प्रतिघातार्थः इत्यत्र प्रतिघातः नाम निवारणम्। एवं खेदात् स्त्रीषु प्रवृत्तिर्जायते इत्युक्तं। खेदः नाम रागः इत्यर्थः। एवञ्च इदमत्र अस्माभिः ज्ञातव्यं, ग्राम्यकुक्कुट परदारादौ विशेषनिषेधः वर्तते। अभक्ष्यो ग्राम्यकुक्कुटः न गच्छेत् परदारांश्च इति तत्र निषेधः वर्तते। इतरस्मिन्स्तु अभ्यनुज्ञाफलकः। तेन आरण्यस्य कुक्कुटस्य भक्षणं क्रियते चेत् न दोषाय। एवं स्वदारान् प्रति गच्छति चेत् सोऽपि दोषाय नैव भवति इति। ग्राम्यकुक्कुटभक्षणे परदारागमने च यथा अधर्मः तथा गावी गोणी गोता गोपोतलिका इत्यादीनां शब्दानां प्रयोगः अधर्मजनकः इत्यर्थः। गौः इति साधुशब्दप्रयोगे धर्मोत्पत्तिरूपं फलं व्याकरणशास्त्रेण बोध्यते। एवं स्थिते वैदिकदृष्टान्तोऽपि भगवता भाष्यकृता प्रदर्शितः। वेदे खल्वपि पयोव्रतो ब्राह्मणः यवागोव्रतो राजन्यः आमिक्षाव्रतो वैश्यः इत्युच्यते। व्रतञ्च नाम अभ्यवहारार्थम् उपादीयते। शक्यञ्च अनेन शालिमांसादीन्यपि व्रतयितुं तत्र नियमः क्रियते इति वैदिकः दृष्टान्तः। अपरः वैदिकदृष्टान्तः तथा बैल्वः खादिरो वा यूपः स्यात् इत्युच्यते। यूपश्च नाम पश्वनुबन्धार्थम् उपादीयते। शक्यञ्च अनेन यत्किञ्चिदेव काष्ठम् उच्छ्रित्य अनुच्छ्रित्य वा पशुः अनुबन्धुं तत्र नियमः क्रियते। तथा तृतीयः दृष्टान्तः अग्नौ कपालान्यधिश्रित्य अभिमन्त्रयते भृगूणाम् अंगिरसां धर्मस्य तपसा तप्यध्वम् इति। अंतरेणापि मंत्रम् अग्निः दहनकर्म कपालानि संतापयति। तत्र च नियमः क्रियते। एवं क्रियमाणम् अभ्युदयकारी भवति इत्येवं भगवता भाष्यकारेण त्रयः वैदिकाः दृष्टान्ताः अत्र प्रोक्ताः। अत्र भाष्यकाराणाम् आशयः एवमस्ति। लौकिकदृष्टान्तद्वयस्य प्रदर्शनात् परं भाष्ये
नाम अभक्षो ग्राम्यकुक्कुटः अभक्षो ग्राम्यसूकरः इत्यादि कथनानन्तरं वेदे खल्वपि इत्यारभ्य अभ्युदयकारी भवति इति यावत् त्रयः वैदिकाः दृष्टान्ताः प्रोक्ताः। आद्ये पयो व्रतः इत्यादौ पयः एव व्रतयति अर्थात् आहारत्वेन स्वीकरोति। आमिक्ष नाम तप्ते पयसि दधि योगेन या विकृतिः सा इत्यर्थः। द्वितीये दृष्टान्ते काष्ठम् उच्छ्रित्य अनुच्छ्रित्य वा इत्युक्तम्। उच्छ्रित्य नाम सन्तक्ष्य इत्यर्थः, नाम सन्तक्षणं कृत्वा इत्यर्थः। एवम् अनुच्छ्रित्य इत्युक्ते असन्तक्ष्य सन्तक्षणम् अकृत्वा इति। तृतीये दृष्टान्ते एवं क्रियमाणं नाम मन्त्रोच्चारणपूर्वकं क्रियमाणम् अधिश्रयणम् अभ्युदयकारी इत्युक्ते अतिशयेन औन्नत्यं करोति इत्यर्थः। अभ्युदयो नाम औन्नत्यम्, अतिशयेन औन्नत्यं तत्करोति इत्यर्थः। एवम् एतावता लौकिकाः दृष्टान्ताः वैदिकाश्च दृष्टान्ताः पूर्वं प्रोक्ताः, समन्वयश्च तत्र कृतः, भाष्यार्थविवरणोऽपि जातम्। सम्प्रति दार्ष्टान्तिके समन्वयः क्रियते। एवम् इहापि समानायाम् अर्थगतौ शब्देन अपशब्देन च धर्मनियमः क्रियते। शब्देनैव अर्थः अभिधेयः न अपशब्देन इति एवं क्रियमाणम् अभ्युदयकारी भवति इति। भाष्ये एवम् इहापि एवं नाम दृष्टान्तैः शास्त्रवाक्यानाम् अदृष्टार्थप्रतिपादकत्वं प्रतिपाद्य सम्प्रति व्याकरणशास्त्रीयं सिद्धान्तम् एवमिहापि इत्यादिना प्रतिपादयति। एवम् इत्युक्ते पूर्वोक्तेषु दृष्टान्तेषु इव इहापि नाम व्याकरणशास्त्रेऽपि शब्देन अर्थात् साधुशब्देन एवं अपशब्देन नाम असाधुशब्देन समानायां तुल्यायाम् अर्थगतौ अर्थावबोधे पूर्वमुक्तम्। गौः इत्यनेनापि बोधो जायते, गावी गोणी इत्यादि शब्दैः बोधो जायते। अर्थगतौ अर्थावबोधः यद्यपि समानः, तत्र धर्मनियमः क्रियते। नाम साधुभिरेव शब्दैः भाषितव्यम् इति नियमः। एवं क्रियमाणम् इत्युक्ते शास्त्रज्ञानपूर्वकम् उच्चारणम् अभ्युदयकारी अतिशयेन औन्नत्यं प्राप्नोति। अनया रीत्या व्याकरणं धर्मजनकम् इति प्रतिपादितम्। एतावता कथं व्याकरणशास्त्रं धर्मनियामकं भवति इत्यत्र लौकिकवैदिकदृष्टान्तपुरस्सरं प्रस्तुतं। सारः कः तत्रागतः इत्युक्ते शास्त्रेण धर्मनियमः क्रियते इत्युक्ते साधुशब्दैरेव भाषितव्यं न तु असाधुशब्दैः इत्येतत् सः प्रघट्टः जातः। सम्प्रति कश्चन आक्षेपः अत्र कृतः। अस्त्यप्रयुक्तः इति। सन्ति वै शब्दाः अप्रयुक्ताः तद्यथा ऊष तेर चक्र पेच इति। किमतः यत् सन्ति अप्रयुक्ताः प्रयोगाद्धिभवान् शब्दानां साधुत्वम् अध्यवस्यति। ये इदानीम् अप्रयुक्ताः नामी साधवः स्युः इति भाष्यम्। अयमाशयः व्याकरणशास्त्रं प्रयुक्तशब्दमूलकम्।
शिष्टैः प्रयुक्ताः ये शब्दाः ते शब्दाः व्याकरणशास्त्रेण अन्वाख्यायन्ते। नाम गवादयः ये शब्दाः शिष्टैः प्रयुक्ताः तेषां शब्दानाम् अन्वाख्यानम् अनेन शास्त्रेण क्रियते। एवं स्थिते ऊषा, तेर, चक्र, पेच इत्येवमाद्याः शब्दाः शिष्टैः कुत्रापि न प्रयुक्ताः, किन्तु तेषामपि शब्दानाम् अन्वाख्यानं व्याकरणशास्त्रेण क्रियते। कथम् एवं क्रियते? यतोहि पूर्वे उक्तं प्रयोगशरणं व्याकरणं प्रयुक्तशब्दमूलकमिदम्। एते च ऊषा तेर इत्यादयः शब्दाः लोके क्वापि न प्रयुक्ताः एव। तर्हि एतेषाम् अन्वाख्यानं कथं क्रियते इत्याशयेन अस्त्यप्रयुक्तः इत्युक्तम्। अत्र किञ्चित् भाष्यग्रन्थं परिशीलयामश्चेत् अस्त्यप्रयुक्तः इति वाक्ये अस्ति इति एकवचनान्तः शब्दः अस्ति वार्तिके। भाष्यकाराणां व्याख्याने सन्ति वै शब्दाः अप्रयुक्ताः इति। एतादृश अंशः पूर्वमागतः। यथा कानि पुनः व्याकरणशास्त्रस्य शब्दानुशासनस्य प्रयोजनानि इति बहुवचनान्तेन प्रश्नः। रक्षोहागमलघ्वसन्देहाः प्रयोजनम् इति एकवचनान्तेन समाधानं पूर्वमागतं। तद्वत् प्रकृतेऽपि तत्र कारणमुक्तं। किमर्थं तत्र बहुवचनं किमर्थम् एकवचनम् इत्यादि विस्तरेण पूर्वं प्रोक्तं। सः विषयः इदानीं पुनः न प्रस्तूयते। प्रकृते अस्त्यप्रयुक्तः इति वार्तिकाराणां वचने अस्ति इत्येकवचनं, सन्ति वै शब्दाः इति भाष्यकाराणां विवरणे बहुवचनं। कथमित्युक्ते किमपि नास्ति, अस्ति इत्येकवचनं जात्यभिप्रायेण, सन्ति इति विवरणं व्यक्त्यभिप्रायेण। जातिपक्षमाश्रित्य अस्ति इति एकवचनं प्रयुक्तं, व्यक्तिपक्षमाश्रित्य सन्ति इति तत्र दत्तम् इति। एवञ्च ऊष इत्यादीनां कथं वा अत्र साधुत्वं प्रतिपाद्यते अनेन शास्त्रेण इति प्रष्टुः आशयः। तत्र अस्त्यप्रयुक्तः इति यदुक्तं तत्र भाष्यकाराः आक्षिपन्ति। इदं तावत् विप्रतिषिद्धं यदुच्यते सन्ति वै शब्दाः अप्रयुक्ताः। अत्र वाक्यं किञ्चित् सुष्ठु द्रष्टव्यं। सन्ति वै शब्दाः, शब्दाः सन्ति किन्तु अप्रयुक्ताः इति कथनम् इदं तावत् विप्रतिषिद्धं यदुच्यते सन्ति वै शब्दाः अप्रयुक्ताः इति। यदि सन्ति तर्हि न अप्रयुक्ताः, अथ अप्रयुक्ताः न सन्ति, किन्तु भवता किमुच्यते सन्ति च अप्रयुक्ताश्च इति विप्रतिषिद्धमिदं, नाम विरुद्धं, परस्परं विरुद्धम् इत्यर्थः। यतः प्रयुञ्जान एव खलु भवानाः सन्ति शब्दाः अप्रयुक्ताः। भवता एव ऊष, तेर, चक्र, पेच इति शब्दाः प्रयुज्यन्ते। प्रयुञ्जानेव खलु भवानाः सन्ति शब्दाः अप्रयुक्ताः इति। कश्च इदानीम् अन्यः भवज्जातीयकः पुरुषः शब्दानां प्रयोगे साधुः स्यात्। भवानस्तु उत्तमः वैयाकरणः। भवता ऊषा, तेरा, चक्र, पेच इत्यादीनां शब्दानां प्रयोगः कृत एव। भवदपेक्षया प्रशस्यः पुरुषः कः भवितुमर्हति? अतः सन्ति वै शब्दाः अप्रयुक्ताः इति भवता यदुच्यते इदं तु परस्परं विरुद्धमेव इति भाष्यकाराणाम् आशयः। तदानीं समाधानमुक्तं, भोः
नैतद्विप्रतिषिद्धं सन्तीति तावद् ब्रूमः यत् एतान् शास्त्रविदः शास्त्रेण अनुविदधते अप्रयुक्ताः इति ब्रूमः यत् लोके अप्रयुक्ताः इति। यदपि उच्यते कश्च इदानीम् अन्यो भवज्जातीयकः पुरुषः शब्दानां प्रयोगे साधु स्यात् इति न ब्रूमः अस्माभिः अप्रयुक्ताः इति। किं तर्हि लोके अप्रयुक्ताः इति। अत्र भाष्यकाराणाम् अयमाशयः। एतत् विरुद्धं विप्रतिषिद्धम् इत्युक्तम्। एतत् नाम सन्ति वै शब्दाः अप्रयुक्ताः इति कथनं न विप्रतिषिद्धं न हि परस्परविरुद्धं सन्तीति तावद् ब्रूमः इत्युक्ते लिण् मध्यमपुरुषबहुवचनान्ताः वर्तन्ते इति वदामः। अत्र वस्तुतः ऊष तेर चक्र पेच इति तिङन्ताः एते शब्दाः। वस निवासे इति धातोः लिण् मध्यमपुरुषबहुवचने ऊषा इति रूपम्। तृ प्लवन तरणयोः इति धातोः लिण् मध्यमपुरुषबहुवचने तेर। डुपचष्पाके इति धातोः लिण् मध्यमपुरुषे बहुवचने पेच। एवं डुकुरीकरणे इति धातोः लिण् मध्यमपुरुषबहुवचने चक्र इति रूपम्। अतः लिण् मध्यमपुरुषबहुवचनान्ताः वर्तन्ते इति वदामः। यत् यतः नाम यस्मात् कारणात् शास्त्रविदः इत्युक्ते वैयाकरणाः शास्त्रेण शब्दशास्त्रानुसारेण अनुविदधते नाम प्रक्रियां दर्शयन्ति एतेषां शब्दानाम् इति हेतोः सन्ति इत्युक्ते अस्माकम् उद्देश्यमिदं नाम प्रक्रियादृष्ट्या सन्ति। अप्रयुक्ताः इति ब्रूमः न प्रयुक्ताः इति वदामः। कथं वदामः इत्युक्ते यत् यतः लोके अप्रयुक्ताः इति नाम शब्दप्रयोक्तृभिः कैरपि एते शब्दाः न प्रयुक्ताः इति। अतः अस्माकं वचनं परस्परं विरुद्धं नास्ति एव। किञ्च यदपि उच्यते नाम अन्यदपि भवता उच्यते यत् शब्दानां प्रयोगे इदानीं सम्प्रति भवज्जातीयकः इत्युक्ते त्वत्सदृशः। त्वत्सदृशः नाम मत्सदृशः अन्यः माम् उद्दिश्य भवता उच्यते। अन्यः पुरुषः वैयाकरणः कः साधुः स्यात् को वा उत्तमः इति। तत्र उत्तरम् अस्माभिः अप्रयुक्ताः इति न वदामः। लोके अस्मिन् लोके न प्रयुक्ताः इति। एतावता यः आक्षेपः जातः तत्र समाधानम् अस्त्यप्रयुक्त इति चेत् एतावता तव आक्षेपः कः? शास्त्रप्रक्रियादृष्ट्या केचन शब्दाः सन्ति लोके एतेषां शब्दानां प्रयोगः नास्ति इति किल। इदं न अस्त्यप्रयुक्तः इति चेत् न अर्थे शब्दप्रयोगात् अस्त्यप्रयुक्त इति चेत् तन्न किं कारणम् अर्थे शब्दप्रयोगात् अर्थे शब्दाः प्रयुज्यन्ते सन्ति च येषां शब्दानाम् अर्थाः येषु अर्थेषु प्रयुज्यन्ते। नाम अयम् आक्षेपः भवता यः कृतः सः न युज्यते। कुतः इत्युक्ते अर्थज्ञानार्थं शब्दानां प्रयोगः क्रियते। ऊष तेर चक्र पेच इत्यादीनाम् अर्थस्य सद्भावात् वाचकाः सन्त्येव। एवञ्च अर्थसद्भावः शब्दसद्भावे लिङ्गम्। अर्थः अस्ति इत्युक्ते अवश्यं तद्वाचकः शब्दः भवेदेव। शब्देन विना अर्थज्ञानं नैव उपपद्यते। अनन्तरम् एतेषां नाम ऊषातेरा चक्रापेच इत्यादयः न प्रयुज्यन्ते इत्युक्तं किल।
किं कारणम् इत्युक्ते अप्रयोगः खल्वपि येषां न्याय्यः कुतः प्रयोगान्यत्वात् यत् एतेषां शब्दानाम् अर्थे अन्यान् शब्दान् प्रयुञ्जते तद्यथा ऊष इत्यस्य शब्दस्य अर्थे क्वयोऽयम् उषिताः तेरा इत्यस्य शब्दस्य अर्थे क्वयोऽयं तीर्णाः इति लोके प्रयोगः अस्ति। चक्रा इत्यस्य अर्थे क्वयोऽयं कृतवन्तः पेचा इत्यस्य अर्थे क्वयोऽयं पक्ववन्तः। अतः ऊषा तेरा चक्रा पेचा इत्येतेषां प्रयोगः कुतः नास्ति इत्युक्ते लोके पर्यायशब्दाः प्रयुज्यन्ते। यथा कश्चन इन्द्रशब्दं प्रयुङ्क्ते तस्मिन्नेव अर्थे अन्यः भवति देवपतिः इति शचीपतिः इत्येवं रीत्या भवानीपतिः इति कश्चन ईश्वरवाचकत्वेन प्रयुङ्क्ते अन्यः मृडः इति। अतः पर्यायशब्दाः सन्ति इति हेतोः ऊषा तेरा चक्रा पेच इत्यादीनां शब्दानां स्थाने पर्यायशब्दाः प्रयुक्ताः इति हेतोः एतेषां प्रयोगः न दृश्यते इति भाष्यकाराणाम् आशयः। अनन्तरम् अन्यदपि अस्मिन् प्रसङ्गे भगवता पतञ्जलिना प्रोक्तं यद्यपि अप्रयुक्ताः नाम लोके प्रयोगः नास्ति इति बहुधा उच्यते भवतु एतेषां शब्दानां प्रयोगः नास्ति इत्येव चिन्तयामः किन्तु अवश्यं दीर्घसत्रवत् लक्षणेन अनुविधेयाः तद्यथा दीर्घसत्राणि वार्षशतिकानि वार्षसहस्रकाणि च सन्ति न च अद्यत्वे कश्चिदप्याहरति केवलं ऋषिसम्प्रदायो धर्म इति कृत्वा याज्ञिकाः शास्त्रेण अनुविदधते तद्वत् प्रकृतेऽपि इति। अत्र अनन्तरम् उच्यते सर्वे खल्वप्येते शब्दाः देशान्तरेषु प्रयुज्यन्ते ऊषा तेरा चक्रा पेचा इत्यादीनां शब्दानां कुत्रापि प्रयोगः नास्ति इति भवता उक्तं किल अवश्यं देशान्तरेषु इत्युक्ते प्रदेशान्तरेषु एतेषां प्रयोगः अस्त्येव। तदनन्तरं पूर्वपक्षिणा पृष्टं न चै उपलभ्यन्ते प्रयोगाः सन्ति भवता उच्यते किन्तु कुत्रापि उपलब्धिः नास्ति किल इत्युक्ते भगवता पतञ्जलिना उक्तं रे उपलब्धौ यत्र क्रियतां महान् शब्दस्य प्रयोगविषयः सप्तद्वीपा वसुमती त्रयो लोकाः चत्वारः वेदाः सांगाः सरहस्याः बहुधा भिन्नाः एकशतम् अध्वर्युशाखाः सहस्रवर्त्मा सामवेदः एकविंशतिधा बाहुरुच्यं नवधा अथर्वणो वेदः वाको वाक्यम् इतिहासः पुराणं वैद्यकम् इत्येतावान् शब्दस्य प्रयोगविषयः एतावन्तं शब्दस्य प्रयोगविषयम् अननिशम्य सन्त्यप्रयुक्ताः इति वचनं केवलं साहसमात्रमेव इति भगवता भाष्यकारेण आक्षेप्ता निन्दितः। उपलब्धौ यत्र क्रियताम् इत्यस्य तदर्थं योगाभ्यासः कर्तव्यः इत्यर्थः। नाम लोके के शब्दाः सन्ति कुत्र कुत्र सन्ति कस्मिन् अर्थे तेषां प्रयोगः अस्ति इति ज्ञानार्थम् अवश्यं योग उपलब्धौ यत्नः इत्युक्ते योगाभ्यासरूपः यत्नः कर्तव्यः इत्यर्थः। सप्तद्वीपा वसुमती इत्युक्तं तत्र सप्तद्वीपाः यस्यां सा सप्तद्वीपा इति बहुव्रीहि समासः। वसुमत्याः विशेषणमिदं वसुमती नाम पृथ्वी। एवं स्थिते के
ते सप्तद्वीपाः इत्युक्ते जम्बुद्वीपः, प्लक्षद्वीपः, शाल्मलिद्वीपः, कुशद्वीपः, क्रौञ्चद्वीपः, शाकद्वीपः, पुष्करद्वीपः इति अस्यां पृथिव्यां सप्तद्वीपाः सन्ति। त्रयो लोकाः इत्युक्तं भूर्लोकः, भुवर्लोकः, सुवर्लोकः। चत्वारः वेदाः इत्युक्ते प्रसिद्धाः एव, ऋग्यजुस्सामाथर्वाख्याः चत्वारः वेदाः। साङ्गाः अङ्गैः सहिताः। अत्र अंगानि नाम शिक्षा व्याकरणं छन्दो नृत्यं ज्योतिषं तथा कल्पस्थिति षडङ्गानि वेदस्याहुर्मनीषिणः इति शिक्षादीनि षड्वेदाङ्गानि प्रसिद्धानि सन्ति। सरहस्याः इत्युक्तं रहस्यैः सहिताः सरहस्याः। रहस्यं नाम इत्युक्ते उपनिषदां रहस्य शब्देन व्यवहारः अस्ति। कदाचित् स्मृतीनामपि रहस्य शब्द व्यवहारः अस्ति। वेद निगूढार्थप्रकाशकत्वात् उपनिषदां वा स्मृतीनां वा रहस्यत्वेन शास्त्रे व्यवहारः अस्ति। अनन्तरं वाकोवाक्यम् इति प्रयुक्तं। किं न वाकोवाक्यम् इत्युक्ते प्रत्युक्तिरूपः ग्रन्थः वाकोवाक्यम्। यथा किं स्विदावपनं महत् इति प्रश्नः। किं स्विदावपनं नाम अत्यन्तं विस्तृतं किम् इति चेत् भूमिरावपनं महत् इति प्रत्युक्तिः। अनया रीत्या प्रश्नः समाधानं, पुनः प्रश्नः पुनः समाधानम् इत्येवं रीत्या यस्मिन् ग्रन्थे भवति तस्य ग्रन्थस्य वाकोवाक्यम् इति व्यवहारः। इतिहासः नाम पूर्वचरित संकीर्तनं। पुराणं नाम वंशाद्यनुकीर्तनं। वैद्यकशब्देन अत्र चरकादीनां ग्रहणम्। एतावन्तम् इत्युक्ते बृहत् प्रमाणकं शब्दविषयं प्रयोगविषयम् अननिशम्य इत्युक्ते अविज्ञाय अप्रयुक्ताः सन्ति नाम वस्तुतः अप्रयुक्ताः सन्ति इति कथनं साहसमात्रमेव इत्युक्ते सहसा बलेन निर्वृत्तम् इत्यर्थे ठक् प्रत्ययः भवति, तेन साहसिकम् इति शब्दः निष्पद्यते। अनन्तरं भवता पृष्टम् ऊषातेराचक्रापेच इत्यादीनां प्रयोगः कुतः नास्ति इति चेत् केचन शब्दाः तत्तद्देशभेदेन तत्रैव देशे व्यवह्रियन्ते। एतस्मिन्श्च अतिमहति शब्दस्य प्रयोगविषये ते शब्दाः तत्र तत्र नियतविषयाः दृश्यन्ते। तद्यथा शवतिः गतिकर्मा कम्बोजेष्वेव भाषितो भवति। शवति शवतः शवन्ति इत्युक्ते कम्बोजे देशे गच्छति इत्यर्थः। विकारे एनम् आर्याः भाषन्ते शव इति। आर्यास्तु शव इति शब्दस्य श्रवणेन नाम मृतदेहस्य तथा व्यवहारः अस्ति। एवं हम्मति हम्मतः हम्मन्ति गच्छति इत्यस्मिन् अर्थे सुराष्ट्रदेशे अयं प्रयोगः। प्राच्यभरते रंहति रंहतः रंहन्ति। आर्यास्तु गच्छति गच्छतः गच्छन्ति इति प्रयोगं कुर्वन्ति। एवं दातिः लवनार्थे प्राच्येषु प्राच्यदेशेषु लवनार्थे दाधातुं प्रयुञ्जते दातिः इति। दात्रम् उदीच्येषु उत्तरदेशेषु तु दात्रशब्दः प्रयुज्यते इति। अनन्तरं भवता अन्योपि नास्ति यः आक्षेपः कृतः ऊषातेराचक्रापेच इत्यादि प्रयोगः नास्ति इति अस्त्येव वेदे। कथं यद्वो रेवती रेवत्यन्तमूष ऊष इत्यत्र प्रयोगः अस्ति। एवं यन्मे नरः श्रुत्यं ब्रह्मचक्र यत्रानश्चक्रं जरसं तनूनाम् इत्येवमादिषु वैदिकप्रयोगेषु
ऊषा चक्र पेच इत्यादीनां प्रयोगः अस्त्येव इति हेतोः अस्त्यप्रयुक्तहिताक्षेपः नैव युज्यते। अनया रीत्या अस्मिन् पाठे व्याकरणशास्त्रं धर्मनियामकं भवति इति, साधुशब्दप्रयोगेणैव धर्मोत्पत्तिः भवति इति, ऊषा तेरा इत्यादीनां प्रयोगाभावे शंका, पर्यायशब्दप्रयोगादेव तेषां प्रयोगाभावः इति निरूपणं, किञ्च वेदे ऊषा तेरा चक्र इत्यादीनां प्रयोगः अस्ति इत्येवम् एते अंशाः अस्मिन् पाठे विचारिताः इति शम्।